ऋतेन ऋतमपीहितम् ध्रुवम् वां सूर्यस्य यत्र विमुचन्त्यश्वान् दश सदा सगतस्थस्तदेकम् देवानाम् श्रेष्ठम् वपूषामपश्यम् तत्सु वाम् मित्रावरुणामहित्वमीर्मातश्चुषीरभिर्दुदुह्रे विश्वाः पिन्वधस्वसरस्य धेनामनो वामेकः पविरावर्त अधारयदम् पृथिवीमुदद्याम् मित्रराजानावरुणामहोधिः वर्धयतमोषधेः पिन्वदङ्गा अवदृष्टुम् दृजतम् सुभगदानु आभामश्वासश्रियजो वहन्तु यदरस्मयमुपायन् पर्वाग् घृतस्य निर्निगलो वर्तते वामुपसिन्धवः प्रतिपक्षयन्ति अनुश्रुता ममतिम् वर्ध दुर्वीम् बर्हिरीवयजूषा रक्षमाणा नमस्वन्ता धृतरक्षाधिकर्ते मित्रासाधे वरुणेला स्वन्तः अक्राविगस्ता सुकृते परस्मायन्द्रासाधे वरुणेला स्वन्तः राजानाक्षत्रमघृणीयमाना सहस्रस्थूनम् विवृतः सहाभौ हिरण्यनिगयो अस्य स्थूना विभ्राजते दिव्या अश्वाजानीव भद्रे क्षेत्रे निमितादिल्वीले वासने ममध्वो अधिगत्यस्य हिरण्यरूपमुषसो व्योष्ठावयस्थूरमुदिता सूर्यस्य आरोगतो वरुणमित्रकर्तमतश्चक्षाधे अदितिम् दितिम् च यद्वम् हृष्टम् नाधिविधे सुदानो अच्छिद्रम् धर्म भुवनस्य गोपा तेन नो मित्रावरुणावदृष्टम् दृढा सन्तो जिगीवान्तस्याम भद्रन्नो अपि वादयवनाः ॐ हरिः ॐ ऋतस्योपावधिष्टदोरथम् सत्यधर्माणा परमे व्योमनि यमत्र मित्रावरुणावधो इमम् तस्मै वृष्टिर्मधुमत्पिन्वते दिवः सम्राजावस्य भुवनस्य राजथो मित्रावरुणा विदधे स्वदृशा वृष्टिम् वाम् राधो अमृतत्वमीमहे द्यावा पृथिवी विचरन्ति तन्यवाः सम्राजा उग्रा वृषभा दिवस्पती पृथिव्या मित्रावरुणा विचर्षणी चित्रेभिरभ्रैरुपतिष्ठथो रथम् याम् वर्षयथो असूरस्य मायया मायावाम् मित्रावरुणादिविसृता सूर्यो ज्योतिश्चरति चित्रमायूधम् तमभ्रेण वृष्ट्यागूहथो दिविपर्जन्यद्रप्सा मधुमन्तरीरथे रथम् युञ्जते मरुतः शुभे सुखम् सूरो न मित्रावरुणागविष्टिषु रजांसि चित्रा विचरन्ति तन्यवो दिवः सम्राजापयसानमुक्षतम् वाचम् सुमित्रावरुणा विरामतीम् पर्जन्यश्चित्राम् वदति त्विषीमतीम् अभ्रावासतमरुतस्सु मायजाद्याम् वर्षयतमरुणामारेपसम् धर्माणामित्रावरुणा विपश्चिता प्रतयरक्षेते असूरस्य मायया ऋतेन विश्वम् भुवनम् विराजतः सूर्यमाधत्तो दिवि चित्र्यम् रथम् वरुणम् वोरिषादसमृचा मित्रम् हावामहे परिव्रजेव बाह्वोर्जगन्वाम् सा स्वर्णरम् ता बाहवासु चेतुना प्रयन्तवस्मार्चते सेवम् हि जार्यम् वा विश्वासुक्षासु जोगुवे यन्नो नमस्याम् गतिम् मित्रस्य यायाम् पथा अस्य प्रियस्य सर्वण्यहिंसानस्य सश्चिरे युवाभ्याम् मित्रावरुणो भवन्धेयामृचा यद्धक्षये मघोनाम् स्तोत्रेणाम् च स्फूर्धसे आनो मित्रसुदीदिभिर्वरुणश्च सधस्था स्वेक्षये मघोनाम् सखीनाम् च वृद्धसे
विपन्नो येषु वरुणक्षत्रम् मृगश्च बिभृथः वरुणो राजसातये कृतम् राजे स्वस्तये उच्छन्त्याम् मे यजता देवक्षत्रे ऋषद्गवि श्रुतम् सोमन्नहस्तभिरापद्भिर्धावदन्नराबिभ्रतावर्चनानसम् यश्चिकेदस सुक्रतुर्देवत्रा सब्रवीतुनः वरुणो यस्य दर्शतो मित्रो धावनते गिराः ताहि श्रेष्ठवर्चसा राजानादीर्घश्रुत्तमा तादत्ततीर्ता वृधर्ता वा नाजने जने तावामियानो वसे पूर्वा उपब्रुवे स च स्वश्वासस्सु चेतुना वाजाङ्गभिप्रदावने मित्रो अम्भोश्चिदा दुरुक्षया जगातुम् वनते मित्रस्य हि प्रदूर्वतस्सु मतिरस्ति विधतः वयम् मित्रस्यावशिष्याम सप्रथस्तमे अनेह सस्तोदयः सत्रावरूनशेषसः इमम् मित्रेमम् जनम् जदधः सञ्जनयथः मामघो नः परीक्ष्यतम् मो अस्माकमृषीणाम् गोपीथेन उरुष्यतम् आजीगिदान सुक्रतू देवो वर्तरिषादसा वरुणाय ऋतवे सुदेदधीतः प्रयासे महे ताय क्षत्रमविष्कृतम् सम्यग सूर्या अमासाते अथ व्रते बमानुषाम् स्वा अन्नधायिदर्शतम् तावामेषे रथानामुर्वीम् गव्यूतिमेषाम् शादौ यस्य सुष्टुतिम् दधृक् सोमैर्मनामहे अथायिकाव्या युवम् दक्षस्य पूर्भिरद्भुता निकेतुना जनानाम् चिकेथे भूतदक्षसा तदृतम् पृथिवी भ्रश्रवयेष ऋषीणाम् जयसानावरम् प्रच्छ्वतिक्षरम् जियामभिः आयद्वामि यजक्षसा मित्रभयम् च सूरजाः यजिष्ठे बहुबाह्ये जते महेश्वराज्ये बलित्थादेव निष्कृतमादित्याय जतम् बृहत् वरुणमित्रार्य मन्वर्षिष्ठम् क्षशतमासाथे आयद्योनिम् हिरण्ययम् वरुणमित्रसदथः धर्ताराचर्षणीनाम् यन्तम् सुम्नम् रीषादसा विश्वे हि विश्ववेदसो वरुणो मित्रो अर्यमा व्रतापदेव सच्चिरेपान्तिमर्त्यम् ऋषः ते हि सत्यारितस्पृशऋताभानो जने जने सुनीथासः सुदानवोऽम्भोऽस्तीदुरुचक्रजः को नु वाम् मित्रास्तु तो वरुणो वातनूनाम् तत्सु वामेषते मतिरत्रेभ्यजेषते मतिः प्रभो मित्राय गायत वरुणाय विपागिरा मये क्षत्रावृतम् बृहत् सम्राजाय घृतयो मित्रश्चोभावरुणश्च देवादेवेषु प्रशस्ता दानः शक्तम् पार्थिवस्य महोराजो दिव्यस्य महीवाम् क्षत्रम् देवेषु ऋतमृतेन सपन्ते शिरम् दक्षमासाते अद्रुहा देवौ वर्धेते वृष्टिद्या वारीत्याः बृहस्पतिदानुमत्याः बृहन्तम् गर्तमासाते त्रीरोचनावरुणत्रीम् कृतद्यून् त्रीणि मित्रधारयथो रजांसि आवृधानामपदम् क्षत्रियस्यानुव्रतम् रक्षमाणापजुर्यम् जिरावतीर्वरुणधेनवो वाम् मधुमद्भाम् सिन्धवो मित्रदुह्रे रजस्तस्तुर्वृषभासस्तु श्रेणाम् धिषणानाम् रेतोधा विद्युमन्ताः रातर्देवीमदीतिम् जोहवीमि मध्यन्ति नपुजिता सूर्यस्य राजे मित्रावरुणा सर्वता तेले तोकायतनयाय संयोः या भर्तारा रजसोरोचनस्योदादित्या दिव्या पार्थिवस्य
नवाम् देवा अमृतामीनन्ति व्रतानि मित्रावरुणा ध्रुवाणि पुरुषा जिध्यस्य वो नूनम् वाम् वरुण मित्रवंसी वाम् सुमतिम् तावाम् सम्यगद्रह्वानेषमस्यामधाजसे वयम् ते रुद्रास्याम पादम् नो रुद्रा वायुभिरुदत्रा जेधाम् सुत्रात्रा तुर्यामदस्योऽन्तनूभिः मा कस्याद्भुतक्रतु यक्षम्भूजे मा तनूभिः मा शेषसा मातरसा आनो ग्रन्थम् रिषादसा वरुणमित्रबर्हणाः उपेमम् चारुमध्वरम् विश्वस्य हि प्रचेतसा वरुणमित्रराजतः ईशानाभिप्यतम् धियाः उपनः सुतमागतम् वरुणमित्रदासुषाः अस्य सोमस्य पीतये आमित्रे वरुणे वयम् गीर्भिर्जुहुमो अत्रिवत् निबर्हिषि सततम् सोमपीतये वृतेन स्थो ध्रुवक्षे मा धर्मणा यातयज्जना निबर्हिषि सततम् सोमपीतये मित्रश्च नो वरुणश्च दुषेधाम् यज्ञनिष्टये निबर्हिषि सतताम् सोमपीतये यदद्यस्थः परावति यदर्भावत्यश्विना यद्वा पुरुभूरुभुजायदन्तरिक्षागतम् इहत्या पुरुभूजमा पुरुदंसांसि बिभ्रता वरस्यायाम् यद्रीगो भुवेतुविष्ठमा भुजे ईर्मान्यद्वपुषे वपुश्चक्रम् रथस्य ये मधुः पर्यन्यानाहूढायुगामह्नारजांसि दीयथः तदूषुवामेना कृतम् विश्वायद्वामनुष्टवे नानाजातावरेपसा समस्मे बन्धुने यतुः आयद्वाम् सूर्यारथम् तिष्ठद्रघुष्यतम् सदा परीवामरुषावयो घृणावरन्त आतपाः युवोरत्रिश्चिकेतदिनरा सुम्नेन चेतसा घर्मम् यद्वामरेपसंनासत्यास्नाभूरण्यति उग्रो वाङ्कगुहो ययः शृण्वेयामेषु सन्तनिः यद्वाम् तंसोभिरश्विनात्रन्नरापवर्तति मध्वभूषु माधूयुवारुद्रासिशक्तिभित्युषी यत्समुद्रादिपर्षधः पक्वाः पृक्षो भरन्दवाम् सत्यमिद्वावु अश्विना युवामाहुर्मयो भुवा तायामन्यामहूतमायामन्नामृळयत्तमा इमा ब्रह्माणि वर्धनाश्विभ्याम् सन्तु सन्तमा या दक्षामरथाम् इवावोचाम बृहन्नमाः कूष्ठो देवावश्विनाद्यादिवो मनावसु तच्छ्रवथो मृषन्वसु अद्रिर्वामावीवासति गुहत्यागुगणश्रुता दिवि देवानासत्या कस्मिन्नाय तथो जनेको वाम् नदीनाम् सचा कम् याथक्कम् गच्छ धक्कमच्छायुञ्जाथेरथम् कस्य ब्रह्माणिरण्यथो वयम् वामुष्मसीष्टये पौरम् चेद्योतप्रुतम् पौरायजिन्वथः यदीङ्घ्रिभीततादये सिंहमिव द्रुहस्पदे प्रत्यवानाजुर्योमग्रिमत्कन्नमुञ्जसः युवा यदि कृथः पुनरागाममृण्वे वध्वाः अस्ति हि वामिगस्तोतास्मसि वाम् सन्दृशि श्रिये नो श्रुतम् मागतमवोभिर्वाजिनीवसु को वा मद्यपूरूणामावौ नेमत्यानाम् को विप्रो विप्रवाहसारो यज्ञैर्वाजिनीवसु आवाम् रथो रथानाम् ज्येष्ठो यात्यश्विना पुरुचिरस्मयस्थिराङ्गूढो मर्त्येष्वा समूषु वाम् मधुयुवास्माकमस्तु जकृतिः
अर्वाचीना विचेतसा विभिष्येनेव दीयतम् अश्विनायद्धकर्हि चक्षुश्रोजातमिमम् हवम् अश्वीरोषुभाम् भुजः पृञ्जन्ति सुभामृजाः प्रतिप्रियतमम् रथम् मृगणम् वसुवाहनम् स्तोतावामश्विना वृषिस्तोमेन प्रतिभूषति माध्वीमवश्रुतम् गवम् अत्याजातमश्विना दुरो विश्वा अहंसना तस्रा हिरण्यवर्तनी सुषुम्ना सिन्धुवाघसामाध्वीमवश्रुतम् गवम् आनो रत्नानि बिभ्रतामश्विना गच्छतम् युवम् रुद्रा हिरण्यवर्तनी जुषाणा वाजिनी वसूमाध्वीमवश्रुतम् गवम् सुष्टुभो वामृषण्वसूरथे वाणीत्याहीता उत वाङ्कगुहो मृगः पृक्षः कृणोति वा पुषो माध्वीमवश्रुतम् गवम् बोधिन्मानसा रथ्ये शिराहवनश्रुता विभिच्य वा नमश्विना नियाथो अद्वयाविनम् माध्वीमवश्रुतम् गवम् आवान्नरामनो युजोऽश्वासः पृषितप्सवः वयो वहन्त्वपीतये सहस्विनेभिरश्विना माध्वीमवश्रुतम् गवम् अश्विना वेह गच्छतम् नासत्यामा विवेनतम् तिरश्चिदर्यया परिभक्तिर्जातवदाभ्यामाध्वीमवश्रुतम् गवम् अस्मिन् यज्ञे आदाभ्याजनितारम् शुभस्पति अवश्यमश्विना युवम् गृणन्तमुपभूषथो माध्वीमवश्रुतम् गवम् अभूदुषारुषत्वसुरानिरधाय ऋत्वियाः अयोजिमाम् मृषण्वसूरथो दस्रावमर्त्यो माध्वीमवश्रुतम् गवम् आभात्यग्निरुषसामनीकमुद्विप्राणाम् देवयावाचोऽस्तु अर्वाञ्चानूनम् रथ्येहयातम् विवांसमश्विना घर्मवच्छ न संस्कृतम् प्रमीमीतो गमिष्ठान्ति नूनमश्विनो वस्तु देहा दिवाभिपित्ते वसागमिष्ठा प्रत्यवर्तिन्दासुषे सम्भविष्ठा उतायातम् सङ्गवे प्रातरह्नो मध्यन्ति न उदिता सूर्यस्य दिवारक्तमवसासन्तमेन नेतानीम् प्रीतिरश्विना ददान इदम् इवाम् प्रतिविष्ठानमोक इमे गृहा अश्विनेतम् दुरोणम् आनो दिवो बृहतः पर्वतादाभ्यो यादविषमूर्धम् वहन्ता समश्विनो रवसानूतनेन मजो भुवा सुप्रणीतिगमेम आनो रयम् वहतमोदभीराणा विश्वान्यमृता सौभगानि रातर्यावाना प्रथमाय जध्वम् पुराग्रध्रादररुषः पिबाधः रातर्हि यज्ञमश्विनाः दधाते प्रशंसन्ति कवयः पूर्वभाजाः रातर्यजद्धमश्विनाः हिनोदनसायमस्ति देवया अदृष्टम् उदान्यो अस्मद्यजते विजामः पूर्वः पूर्वो यजमानोपनीयान् हिरण्यध्वम् मधुवर्णो घटस्रः प्रक्षोभम् नागतो वर्तदेवाम् मनोजवाश्विना वातरम् गायेनादियाथो दूरितानि विश्वा यो भूयिष्ठम् नासत्याभ्याम् विवेशजनिष्ठम् व्यक्तोररते विभागे स चोगमस्य पीवरच्छमीभिरणोर्ध्वपासः सतमित्तु दुर्यात् समश्विनो रवसानूतनेन मयो भुवा सुप्रणीतिगमेम आनो रजम् वहतमोद वीराणा विश्वान्यमृता सौभगानि अश्विना गच्छतम् नासत्यामा विवेनतम् हंसावीव पततमासुताङ्कुप अश्विना हरिणावीव गौराविवानुयवसम् हंसावीव पततमासुताङ्कुप
अश्विनावाजिनी वसूजुषेधाम् यज्ञमिष्टये हंसावीव पदतमासुताम् उप अत्रिर्यद्वामवरोहन् पृथिवी समजोहवीन्नाधमाने वयोषा शेनस्य जिज्जवसानूतनेनागच्छतमस्विना सन्तमेन विधीहेष्वनस्पतेजो निःसूष्यन्त्यायिव सुतम् मे अश्विनाहवम् सप्तवध्रिम् च मुञ्चतम् भीता जनाधमानाजर्षजे सप्तवध्रये मायाभीरश्विना इवम् वृक्षम् सञ्च विचाचथः यथा वातः पुष्करणीम् समङ्गयति सर्वदाः एवा ते गर्भये जतुनिरैतु दशमास्यः यथा वातो यथा वनम् यथा समुद्रये जति एवात्मम् दशमास्य सहावेहि जरायूना दशमासाम् च शयानः कुमारो अधिमातरि निरैतो जीवो अक्षतो जीवो जीवन्त्या अधि महेनो अद्य बोधयोषो राजेति विद्मति यथा जिन्नो अबोधयः सत्यस्रवसि बाह्ये सुजाते अश्वसूनृते यासु नीथेसौ चद्रथेव्यौच्छोदुगितर्दिवः साव्युच्छसि यसि सत्यस्रवसि बाह्ये सुजाते अश्वसूनृते सा नो अद्य भरद्वसुर्व्योच्छादुगितर्दिवः यो व्यौच्छसि यसि सत्यस्रवसि बाह्ये सुजाते अश्वसूनृते अभिये त्वा विभावरिस्तोमैर्गृणन्ति वह्नयः मघैर्माघोलिशुश्रियो दामन्वन्तः सुरातयः सुजाते अश्वसूनृते यच्छिद्धिते गणाजिमे छदयन्ति मघत्तये परिचिद्वष्टयो दधुर्ददतो राधो आक्राजम् सुजाते अश्वसूनृते ऐषूधा वीरवर्जसपुषो मघोनिसूरिषु येनो राधांस्यक्रायामघमानो अराधयस्याते अश्वसूनृते तेभ्यो जुम्नम् बृहद्यसपुषो मघोन्यावाह येनो राधांस्यस्यागव्या भजन्तसूरयः सुजाते अश्वसूनृते उत नो गोमतीरिष आवाहातु तर्दिवः साकम् सूर्यस्तरश्मिभिः शुक्लैः सोचद्भिरर्चिभिः सुजाते अश्वसूनृते योच्छादुगितर्दिवो माजिरन्तनुथा अपाः नेत्वास्तेनम् यथा रिपुम् तपादिसूरो अर्चिषा सुजाते अश्वसूनृते एतावद्वेदूषस्त्वम् भूयो वादातुमर्हसि या स्तोतृभ्यो विभावर्युच्छन्ति न प्रमीयसे सुजाते अश्वसूनृते युदद्यामानम् बृहति मृतेन ऋतावारीमरुणप्सम् विभाति देवीमुषसं स्वरावहन्तीम् प्रतिविप्रासो मतिभिर्जरन्ते येषा जनम् दर्शता बोधयन्ती युगान्मसकृम्भतीयात्यग्रे जगद्रथा बृहति विश्वमिन्वोषा ज्योतिर्यच्छत्यग्रे अह्ना येषा गोभीररुणेभिर्युजानाश्रेधन्तीरयुमप्रायुचक्रे पथो रदन्ती सुविताय देवी पूरुष्टुता विश्वभारा विभाति येषाव्येनी भवति द्विबर्हा आविष्कृण्वाना तन्वम् पुरस्तात् ऋतस्य पन्थामन्वेति साधु प्रजानति वनति सोमिनादि येषा शुभ्राणतन्वो विधानोऽर्ज्वेव स्नादिदृशयेनो अस्तात् अपद्वेषो बाधमानातमाम् सुषादिवो दुहिता ज्योतिषागात् येषा प्रदीचीदुहिता दिवोन्रेण्योषेव भद्रानिरीनीते अप्साः योन्वदेदासुषेवार्याणि पुनज्योतिर्युवतिः पूर्वथागः
युञ्जते मन उत युञ्जते धियोभिप्राभिप्रस्य बृहतो विपश्चिताः विहोत्राददेवयुनाविदे गजिन्मही देवस्य सवितुः पनुष्टुतिः विश्वारूपाणि प्रतिमुञ्चते कविः प्रासावीद्भद्रम् द्विपदे चतुष्पदे विनागमख्यत्सविदावरेण्यो न प्रजानामुषसो विराजति यस्य प्रजानमन्मन्ययद्ययद्देवा देवस्य महिमा नमोजसा यः पार्थिवानि विमेशयेत सोरजांसि देवस्य वितामाहित्वरा उदयासि समितस्त्रीणि रोचनोत सूर्यस्य रश्मिभिः समुच्छसि उत रात्रीमुभयतः परीयस उत मित्रो भवसि देवधर्मभिः उदेशीषे प्रसवस्य त्वमेकयिदुत पूषा भवसि देवजामभिः उदेदम् विश्वम् भुवनम् विराजसि स्यावाश्वस्ते सवितस्तोममानसे तत्सवितुर्वृणीमहे वयम् देवस्य भोजनम् श्रेष्ठम् सर्वधातमम् तु रम्भकस्य धीमहि अस्य हि स्वयसस्तरम् सवितुः कश्चन प्रियम् न मिनन्ति स्वराज्यम् स गिरत्नानि दाजुषे सुवाति सविता भगाः तम् भागम् चित्रमीमहे अद्यानो देवसवितः प्रजावत्साभिः सौभगम् परादुष्वप्न्यम् सुव विश्वानि देवसवितर्दुरितानि परासुव यद्भद्रम् तन्नासुव अनागसो अदीतये देवस्य सवितुः सवे विश्वा वामानि धीमहि आविश्वदेवम् सत्पदिम् सूक्तैरद्यावृणीमहे सत्यसवम् सवितारम् य इमे बुभे अहनि पुनयेद्य प्रयुच्छन् स्वाधीर्देवस्य विता य इमा विश्वा जातान्याः श्रावयति श्लोकेन न च सुवादी सविता अच्छावद तव सङ्गेर्भिराभिस्त्वहि पर्जन्यम् नमसा विवास कनिक्रदृषभो जीरदा नूरेतो दधात्योषधीषु गर्भम् वृक्षान्हन्त्युदहन्ति रक्षसो विश्वम् विभाज भुवनम् महावधात् उतानागायीषते वृष्ण्यावतो यत्पर्जन्यस्तनजह्नन्ति दुष्कृताः रथीमकशया स्वाङ्गभिक्षिपन्नाविर्दूतान् क्रीडुते वर्ष्या दूरात् सिंहस्य स्तनथा उदीरते यत्पर्जन्यः कृणुते वर्ष्या अन्नभाः प्रवाता भान्ति पतयन्ति विद्युदबुदोषधीर्जिघते पिन्वते स्वाहा इरा विश्वस्मै भुवनाय जायते यत्पर्जन्यः पृथिवीम् वेतसावति यस्य व्रते पृथिवीरन्नामीति यस्य व्रते सभवज्जर्भूरीति यस्य व्रतमोषधीर्विश्वरूपाः स नः पर्जन्यमहि शर्म यच्छ दिवो नो वृष्टिम् मारुतोररीध्वम् प्रपिन्वत वृष्णो अश्वस्य धाराः अर्वाणेतेन स्तनयिद्रमेह्यपोनिषिञ्चन्न सूरः पितानाः अभिक्रन्दस्तनजगर्भमाधा उदन्वता परीदीया रथेन त्रिधिम् सुकर्षविषीतन्यञ्चम् समाभवन्तूर्ध्वतो निपादाः महान्तम् कोशमुदचारिषिञ्चस्यन्तम् ताम् तुल्याविषीताः पुरस्तात् घृते नद्या वा पृथिवीव्युन्धि सुप्रपाणम् भवत्वभ्याभ्याः यत्पर्जन्यकनिक्रदस्तनजह्नंसि दुष्कृताः प्रतीतम् विश्वम् मोदते यत्किञ्च पृथिव्यामधि अवर्षीर्वर्षमुदुषु गृभाजा गर्धन्वान्यत्येतवाहु
अजीजनवोषधीर्भोजनायकमुदः प्रजाभ्यो विदो मनीषाम् ललित्या पर्वतानाम् क्षिद्रम् बिभर्णिपृथिवी प्रजाभूमिम् प्रवत्वति मह्ना जनोषीमहि स्तोमासस्त्वा विचारिणि प्रतिष्ठोभम् त्यक्तुभिः प्रजावाजन्नहेषन्तम् पेरुपस्यर्जुनि दृढादित्या वनस्पतीर्षोजसा यत्ते अभ्रस्य विद्युतो दिवो वर्षम् दिवृष्टयाः वर्षम् तु ते विभावरि दिवो अभ्रस्य विद्युताः रोहम् तु सर्वबीजान्यवब्रह्मद्विषोजिः प्रथमम् राजे बृहदच्चागभीरम् ब्रह्मप्रियम् वरुणाय श्रुताय वियोजघान समिते वधर्मोपस्थिरे पृथिवीम् सूर्याय वनेषु व्या अन्तरिक्षम् तथा नवाजमर्वत्सुपय उस्र्यासु हृत्सुक्रतम् वरुणो अप्स्वा अग्निम् दिवि सूर्यमदधात्सोमद्रौः नीचीन भारम् वरुणः कबन्धम् प्रससर्जरोदसी अन्तरिक्षम् तेन विश्वस्य भुवनस्य राजाय वह्नवृष्टिर्व्योनत्ति भूम उनत्ति भूमिम् पृथिवीमुदद्याम् यदा दुग्धम् वरुणो वह्यादित् समभ्रेण वसत पर्वतासस्तविषीयन्तः श्रदयन्त वीराः इमामूष्वासुरस्य श्रुतस्य महीम् मायाम् वरुणस्य प्रवोचम् मानेनेव तस्थिवाम् अन्तरिक्षे वियोममे पृथिवीम् सूर्येण इमामूलुकवितपस्य मायाम् महीम् देवस्य न किरादधर्ष एकम् यदुद्रान प्रणन्त्येनीरासिञ्चन्ति रवनायः समुद्रम् हर्यम् यम् वरुणमित्र्यम् वासखायम् वासतमिद्भ्रातरम् वा वेशम् वा नित्यम् वरुणारणम् वा यत्सीमाकश्च कृमासि श्रथस्तत् हितवासो यद्रिर्वुर्न जीवयद्वाघा सत्यमुदयन्न विद्म सर्वाता विश्वसिधिरेव देवाधाते स्याम वरुणः प्रियासाः इन्द्राग्नेयमवध उभावाजेषु मर्त्यम् दृढाजित्सप्रभेददिद्युम्नावाणीरिवत्रितः जापृतरासु दुष्टराजावाजेषु स्रवाय्या या पञ्चदर्शनीरवीन्द्राग्नीताः वामहे तयोरिदमवच्छपस्तिग्मा दिग्जन्मघो नोः प्रतिदृढागभश्चोर्गवाम् रत्रघ्नजेषते वामेषे रथानामिन्द्राग्निः वामहे पतीतुरस्य राधसो विद्वांसागिर्वणस्तमा तादृहन्तामनुज्योन्मर्ताय देवापदभा अर्हन्ताचित्पुरो दधेंसेव देवावर्वते येन्द्रादिभ्यामहादिहव्यम् सोष्यम् घृतान्नपूतमद्रीभिः तासूरिषुस्रवो बृहद्रयम् गृणत्सो दिधृतमिषम् गृणत्सो दिधृतम् प्रभो महे मतयो यन्त विष्णवे मरुत्ताजे गिरिजाजे भजामारुत् प्रसर्धाय प्रयज्यवे सुखादये तपसे भन्तदिष्टये धुनिम् वृदाय सपसे प्रये जातामाहिनाये चनुस्वयम् प्रविद्मना बृहदाये भजामारुत् कृत्वा तद्वो मरुतो नाधिषेदो दानामह्नाददेशावशिष्टासो नाद्रयः प्रजे दिवो बृहदशृण्भिरे गिरा सुक्वालस्वभ्याये भजामारुत् न येषाभिरीसधस्तयेष्टा अग्नयो न स्वविद्युतः प्रस्पन्द्रासो धुनीनाम् स चक्रमे महतो विरोरुक्रमः समानस्मात् सदसये भजामारुत्
यदायुक्तत्मना स्वादधिष्णुभिर्विष्पर्धसोऽपि माहसो जिगातिसे वृधो गृहीः स्वनो नवो वाङ्ग्रेजयद्विषात्येषो यिस्तविषये वयामारुत् येनासकन्दरिञ्जतस्वरो जिडस्थारस्मानो हिरण्यया स्वायुधा स युष्मिनाः अपारो वो महिमा वृद्धतवसस्त्वेषम् समो वत्ते वयामारुत् स्थादारोगिप्रसीदौ मन्त्रिशिस्तनतेन पुरुष्यता निजस्सु सुक्वाम् सोनाग्नजाः ते रुद्राधस्सुमघा अग्नयो यथा विद्युम्ना वन्त्वे वयामारुत् दीर्घम् ऋतुपप्रदे सद्मपार्थिवम् येषामज्वेष्वामहसर्धाम् सद्भूतैरसाम् अद्वेषो नो मरुतो गातुमेत न श्रोताहमम् जगुरे वयामारुत् विष्णोर्महस्स मन्यवोजियोतनस्मद्रथ्यो ओ न दंसना पद्मेषान्ति सनुतः गन्धानो यज्ञम् यज्ञिया सुसविश्रोताहवपरक्षये वयामारुत् ज्येष्ठासो न पर्वतासोऽव्यो मनियूयन्तस्य प्रचेतसस्यात दुर्धर्तवोरिलः हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनाथप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषता कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिवोपह्वये श्रियम् चन्द्राम् प्रभाताम् यशसा ज्वलन्तीम् श्रियम् लोके देवदृष्टामुदाराम् ताम् पद्मिनीभीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेनस्य ताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुसन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिनाथः प्रादर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुत्पिपासाबलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्नुत मे गृहात् गन्धद्वाराम् दुराधरणाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वाचय मे कुले मातरम् पद्ममालिनीम् आपसृजन्तः स्निग्धानि चिक्रीतवस मे गृहे निज देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आर्द्राम् जःकर्णीम् जष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान् विन्देयम् पुरुषानहम् यस्सुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वाहम् सूक्तम् पञ्चदशर्चम् च श्रीकामः सततम् जपेत् पद्मानने पद्मपूरो पद्माक्षी पद्मसम्भवे तन्मे भजति पद्माक्षी येन सौख्यम् लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने
धनम् मे ददाम् देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मधरागदाक्षि विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मम् मयि सन्निधत्स्व पुत्रपौत्रधनम् धान्यम् हस्त्यश्वाय गवेरथम् प्रजानाम् भवति माता आयुष्मन्तम् करोतु मे धनमग्निर्धनम् वायुर्धनम् सूर्यो धनम् वसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमश्नुते वैरतेजसोमम् विपदु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनः न क्रोधो न च मात्सर्यम् न लोभो नाशुभावातिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत् सरसि च निलये सरोजहस्ते धवलधराम् सुखगन्धमाल्यशोभे भगवतिहरिवल्लभे मनोज्ञे त्रिभुवनभूतिहरि प्रसीद मह्यम् विष्णुपत्नीम् क्षमाम् देवीम् माधवीम् माधवप्रियाम् लक्ष्मीम् प्रियसखीम् देवीम् नमाम्यच्युतवल्लभाम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात् शोभमानम् महीयते धान्यम् धनम् वशम् बहुपुत्रलाभम् सतसंवत्सरम् दीर्घमायुः विश्वेश्वराय नमः ह्यग्ने प्रथमो पदोतास्याधियो अभवोदस्महोता त्वम् धीम् मृगन्न कृणोद्दुष्टरे दुसहो विश्वस्मै सहसे सहध्यै अधाहोतान्यसीदो जिजीयानिरस्पदयिषयन्नेभ्यः सन् तम् द्वारः प्रथमम् देवयन्तो महो राजे चितयन्तो अनुग्मन् प्रदेवयन्तम् बहुभिर्वसव्यैस्तेरयम् जागृवांसो अनुग्मन् रुसन्तमग्निम् दर्शनम् बृहन्तम् वपावन्तम् विश्वहादिदिवांसम् पदम् देवस्य नमसाव्यन्तश्रवस्य वस्रव आपन्नमृक्तम् नामानि चिद्दधिरे यज्ञियानि भद्रायान्तेर्णयन्तसन्दृष्टौ त्वाम् वर्धम् दक्षिणयः पृथिव्याम् त्वाम् राय उभयासो जनानाम् त्वम् कालादरणे चेत्यो भोः पिता माता सदमिन्मानुषाणाम् सपर्येण्यः स प्रियो विक्ष्वा अग्निर्होता मन्त्रो निषसादादिजीयान् तन्वा भयन्तमादीदिवाम् समुपज्ञपाधो नमसा सदेम तन्त्वा भयम् शुद्ध्यो ओनव्यामग्ने सुम्नायवाजीमहे देवयन्ताः त्वम् विशो अनयोदीद्यानो दिवो अग्ने बृहतारोचनेन विशाम् कविम् विश्वतिम् सस्वदीनाम् निदोषनम् वृषभम् चर्षणीनाम् रेदीषणि विषयन्तम् पावकम् राजन्तमग्निम् च जतम् राजीनाम् सो अग्नयीजे समेधमत्तो यस्तानत्समिधा हव्यदातिम् य आहोतिम् परिवेदा नमोभिर्विश्वेत्स वामादधे त्वोताः अस्माभूते महीमहे विधेम नमोभिरग्ने समिधोदहव्यैः वेदीषु नो सहसो गीर्भिरुक्तैराते भद्रायाम् सुमतौ यतेम आयस्तथन्तरोदसी विभासाश्रवोभिश्च श्रभस्यास्तरुद्रः बृहद्भिर्वाजैस्तवीरेभिरस्ते रेवद्भिरग्ने वितरम् विभाहि नृपद्वसोऽसदमिद्धेह्यस्ते भूरितोकायतनायाय पश्वः पूर्वीर्षो बृहतीरारे अघा अस्मे भद्रासो श्रवसानि सन्तु
पुरोण्यग्ने पुरुधात्वाजावसूनिराजन् वसुतादे अस्याम् पुरोणिहित्वे पूर्वारसञ्जग्ने वसु विधते राजनित्वे भद्रम् नो अभिवादयमनाः